धनानि जीवितं चैव परार्थे प्राज्ञ उत्सृजेत् सन्निमित्ते वरं त्यागो विनाशे नियते सति। अस्य श्लोकस्य भावः अस्ति यत् यदा धनस्य जीवनस्य च विनाशः निश्चितः एव तदा बुद्धिमान् जनः सन्निमित्ते अर्थात् उत्तमकारणे स्थिते सति एतयोः त्यागमेव कुर्यात्। प्रियछात्राः, नमो नमः। पूर्वम् अस्माभिः अष्टमकक्षायाः दीपकम् इति पाठ्यपुस्तकस्य दशमपाठान्तर्गतः सन्निमित्ते वरं त्यागः इत्यस्य प्रथमभागः क-भागो वा पठितः, यत्र स्वामीभक्तस्य वीरवरस्य कथा वर्तते। तस्यैव द्वितीयं भागं सन्निमित्ते वरं त्यागः ख-भागः इति 11 पाठम् अद्य वयं पठिष्यामः। छात्राः, अस्मिन् लोके दृश्यते यत् नीतिशास्त्रस्य ज्ञानं कथामार्गेण अत्यन्तं सुलभं भवति। संस्कृतसाहित्ये च अनेके कथाग्रन्थाः सन्ति। तेषु एव प्रसिद्धः एकः कथाग्रन्थः अस्ति हितोपदेशः। हितोपदेशादेव गृहीता एषा कथा, यत्र वीरवरनामकस्य एकस्य कर्तव्यनिष्ठस्य राजपुत्रस्य महान् त्यागः वर्णितः। तस्य स्वामीभक्तिः, राष्ट्राय समर्पणभावः च अतुलनीयः वर्तते। आगच्छन्तु छात्राः, गतसत्रे श्रुतां कथाम् अधुना संक्षेपेण शृणुमः। पुनश्चाग्रे अवशिष्टां कथामपि अद्य श्रोष्यामः। शोभावती नाम्नी काचन नगरी, तत्र शूद्रको नाम एकः महापराक्रमी राजा निवसति स्म। वीरवरः नाम कश्चित् राजपुरुषः राज्ञः शूद्रकस्य सेवकरूपेण नियुक्तः भवति। सः प्रतिदिनं सुवर्णशतचतुष्टयं वेतनरूपेण प्राप्नोति। प्राप्तवेतनस्य अर्धं सः देवकार्ये नियोजयति। अवशिष्टस्य चतुर्थांशं दरिद्रेभ्यः बण्टयति। पुनः अवशिष्टस्य चतुर्थांशं भोजनादिनिमित्तं स्वपत्न्याः हस्ते अर्पयति। सः अहर्निशं राजद्वारे स्वखड्गमादाय रक्षकरूपेण स्थित्वा पूर्णनिष्ठया सेवां करोति। एकदा रात्रौ सः करुणक्रन्दनध्वनिं शृणोति। राज्ञः आदेशेन च तं ध्वनिम् अनुसृत्य नगरात् बहिः गच्छति। तत्र सः एकां दिव्याभरणभूषितां रोदनपरां सुन्दरीं पश्यति। यदा सः रोदनस्य कारणं पृच्छति तदा सा सुन्दरी वदति, अहं राज्ञः शूद्रकस्य राजलक्ष्मीः अस्मि। दिनत्रयानन्तरं राज्ञः मृत्युः भविष्यति। अहमपि राज्यं त्यक्त्वा इतः गमिष्यामि इति। तदा दुःखितः वीरवरः राज्ञः दीर्घायुषः उपायं पृच्छति। तस्य उत्तरे राजलक्ष्मीः एकं दुस्साध्यम् उपायं सूचयति। सा वदति यत् यदि वीरवरः स्वस्य सर्वप्रियं वस्तु देव्यै सर्वमङ्गलायै उपहाररूपेण समर्पयति तर्हि राजा चिरं वर्षशतं जीविष्यति। ततश्च राजलक्ष्मीरपि चिरं स्थास्यति। वीरवरस्य पृष्ठे समागतः राजा शूद्रकः उभयोः सम्पूर्णं संवादं शृणोति। अत्रैव प्रथमः भागः समाप्तः जातः इति वयं स्मरामः एव। वदन्तु छात्राः, किं भवन्तः
अग्रिमां कथां श्रोतुम् उत्सुकाः व्याकुलाः न वेति। अस्तु अस्तु, अलम् उत्सुकतया शृण्वन्तु आगामिकथांशम्। वीरवरः गृहमागत्य सम्पूर्णं वृत्तान्तं स्वपरिवारं वर्णयति। तदा वीरवरस्य पुत्रः शक्तिधरः प्रसन्नतया वदति, पितः, जानाम्यहं भवतः सर्वप्रियं वस्तु अहमेव। अधुना को विलम्बः? सः आत्मसमर्पणाय सिद्धः भवति। वीरवरस्य पत्नी वेदरता, पुत्री वीरवती च स्वामिना स्वीकृतस्य व्रतस्य परिपालनाय पुत्रसमर्पणरूप दुस्साध्यस्य कार्यस्य सहर्षं समर्थनं कुरुतः। तन्निमित्तं सर्वे देव्याः सर्वमङ्गलायाः आयतनं गच्छन्ति। तदा वीरवरः देवी पूजां विधाय, प्रसीद देवी, विजयतां महाराजः शूद्रकः, गृह्यताम् एष मया प्रदत्त उपहारः इत्युक्त्वा स्वपुत्रं समर्पयति। पुत्रवियुक्तस्य मे नास्ति जीवनस्य किमपि उद्देश्यम् इति विचिन्त्य आत्मानम् अपि देव्यै समर्पयति। तस्य पत्नी पुत्री चापि स्वदेहं देव्यै समर्पयतः। एतत् सर्वं दृश्यं राजा शूद्रकः दूरादेव पश्यति स्म। सः चिन्तयति, अहो, जायन्ते च म्रियन्ते च मादृशाः क्षुद्रजन्तवः, जायन्ते च म्रियन्ते च मादृशाः क्षुद्रजन्तवः, अनेन सदृशो लोके न भूतो न भविष्यति, न भूतो न भविष्यति। अर्थात् मत्सदृशाः तुच्छ प्राणिनः तु अस्यां पृथिव्यां पुनः पुनः जन्म मरणं च प्राप्नुवन्ति, परं वीरवरसदृशः जनः अस्मिन् संसारे न तु पूर्वं जातः न च भविष्यत्काले भविष्यति। तदा राजा सर्वमङ्गलां देवीं प्रार्थयति, अयि मातः, अहं राज्यं जीवनं वा न इच्छामि, मम सर्वस्वम् अपि स्वीकरोतु। एवमुक्त्वा सः स्वकीयं जीवनम् अर्पयितुं सज्जः भवति। तदा देवी प्रत्यक्षीभूय वदति, वत्स, अलं साहसेन, अहं त्वयि प्रसन्ना अस्मि। इदानीं ते राज्यभङ्गः न भविष्यति। तदा राजा वदति, यदि भगवती मयि प्रसन्ना तर्हि मम आयुः शेषेणापि प्रत्यावर्तेत राजपुत्रो वीरवरः। तस्य पुत्रः, पत्नी, दुहिता चापि पुनः जीवनं प्राप्नुवन्तु। प्रसन्ना भगवती सपरिवाराय वीरवराय जीवनं प्रददाति। ततः सपरिवारः वीरवरः सानन्दं स्वगृहं गच्छति। नृपतिरपि सर्वैः अलक्षित एव स्वप्रासादं गच्छति। अपरस्मिन् दिने वीरवरः पुनः राजद्वारी सेवानिरतो भवति। राजा वीरवरं पृच्छति, का वार्ता राजपुत्र? वीरवरः उत्तरति, न कापि तथा विशिष्टा वार्ता राजन्, सा रोदनपरा नारी मद्दर्शनाददृश्यतां गता इति। राजा तस्य स्वामी भक्तिं कर्तव्यपरायणतां च दृष्ट्वा अति प्रसन्नः भवति। वीरवरः राज्ञः परमां प्रीतिं प्राप्नोति। राजा शूद्रकः समग्रं कर्णाटकप्रदेशं राजपुत्राय वीरवराय यच्छति। प्रिय छात्राः, अद्य अस्माभिः पठिता वीरवरस्य स्वामीभक्तिः, कर्तव्यपरायणतायाश्च कथा। अहं चिन्तयामि यत् एषा कथा अस्माकं चरित्रस्य, व्यक्तित्वस्य च उन्नयने सहायिका भविष्यति।
अस्माकं सर्वेषां जीवने अध्ययने च आनन्दं कामयमाना अहम् अधुना विस्तरात् विरमामि। नमो नमः। जयतु भारतदेशः, जयतु संस्कृतभाषा।